गोविंद नाम संकीर्तनं गोविंद गोविंद इति श्रीमद्भागवत महापुराणं तृतीय स्कंदः अथ एकोनविंशोऽध्यायः। देवहूतिरुवाच लक्षणं महदाधीनां प्रकृतेः पुरुषस्य च स्वरूपं लक्ष्यते मीशां येन तत्पारमार्थिकं यथा सांख्येषु कथितं यन्मूलं तत्प्रचक्षते भक्तियोगस्य मे मार्गं ब्रूहि विस्तरशः प्रभो। विरागो येन पुरुषो भगवन् सर्वतो भवेत् आचक्ष्वजीवलोकस्य विविधा मम संसृतिः कालस्येश्वरूपस्य परेषां च परस्य ते स्वरूपं बत कुर्वन्ति यद्देतो कुशलं जनाः लोकस्य मिथ्याभितेरचक्षुषः चिरं प्रसुप्तस्य तमस्य नाश्रये श्रान्तस्य कर्म स्वानुविद्धया धिया त्वमाविरासीः किल योगभास्करः। मैत्रेय उवाच इति मातुर्वचश्लक्ष्णं प्रतिनद्य महामुनिः आबभाषे कुरु श्रेष्ठ प्रीतस्तां करुणार्धितः। श्री भगवान् उवाच भक्तियोगो बहुविधो मार्गैर्भामिनि भाव्यते स्वभावगुणमार्गेण पुंसां भावो विभिद्यते अभिसन्धाय यो हिंसां दम्भं मात्सर्यं एव वा संरम्भी भिन्नदृग्भावं मयि कुर्यात् स तामसः। विषयान् अभिसन्धाय यश ऐश्वर्यं एव वा अर्चाधावर्चयेद्यो मां पृथग्भावः स राजसः। कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणं यजेद्यष्टव्यम् इति वा पृथग्भावः स सात्विकः। मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्ना यथा गङ्गाम्बसोऽम्बुधौ लक्षणं भक्तियोगस्य निर्गुणस्य युधाहृतम् अहेतुक्यव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्य सामीप्य सारूप्यैकत्वमप्युत धीयमानं न गृह्णन्ति विना मत्सेवनं जनाः। स एव भक्तियोगाख्यः आत्यन्तिक उदाहृतः येनातिव्रजत्रिगुणं मद्भावायोपपद्यते निषेवितेनानिमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्तेन नातिहिंस्रेण नित्यशः। मद्धिष्ण्यदर्शनस्पर्श पूजास्तुत्याभिवन्दनैः भूतेषु मद्भावनया सत्त्वेन सङ्गम्येन च महतां बहुमानेन दीनानामनुकम्पया मैत्र्या चैवात्मतुल्येषु यमेन नियमेन च आध्यात्मिकानुश्रवणात् नाम संकीर्तनाच्च मे आर्जवेनार्यसङ्गेन निरहङ्क्रियया तथा मद्धर्मणो गुणैर्येतैः परिसंशुद्धाशयः पुरुषस्याञ्जसाभ्येति श्रुतमात्रगुणं हि माम् यथा वातरतो घ्राणम् आवृङ्क्ते गन्धाशयात् एवं योगरतं चेत आत्मानम् अविकार्यते अहं सर्वेषु भूतेषु भूतात्मावस्थितः सदा तमवज्ञाय मां मर्त्यः कुरुते अर्चा विडम्बनं यो मां सर्वेषु भूतेषु सन्तमात्मानम् ईश्वरं हित्वार्चां भजते मौढ्याद् भस्मन्येव जुहोति सः
द्विषतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमृच्छति अहम् उच्चावचैर्द्रव्यैः क्रिययो उत्पन्नया नगे नैव तुष्योऽर्चितोऽर्चायां भूतग्रामावमानिनः अर्चाधौ अर्चयेत् तावद् ईश्वरं मां स्वकर्म कृते यावन्न वेद स्वहृदि सर्वभूतेष्वस्थितम् आत्मनश्च परस्यापि यः करोत्यन्तरोधरं तस्य भिन्नदृशो मृत्युः विदधे भयमुल्बणम् अत मां सर्वभूतेषु भूतात्मानं कृतालयम् अर्हयेद्धानमानाभ्यां मैत्र्या भिन्नेन चक्षुषा जीवा श्रेष्ठा ह्यजीवानां ततः प्राणभृतः शुभे ततः सचित्ताः प्रवराः ततश्चेन्द्रियवृत्तयः तत्रापि स्पर्शवेदिभ्यः प्रवरारसवेदिनः तेभ्यो गन्धविदः श्रेष्ठाः ततः शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयतो दतः तेषां बहुपधा श्रेष्ठाः चतुष्पादस्ततो द्विपाते ततो वर्णाश्च चत्वारः तेषां ब्राह्मण उत्तमः ब्राह्मणेष्वपि वेदज्ञो ह्यर्थज्ञोऽभ्यधिकस्ततः अर्थज्ञात् संशयच्छेता ततः श्रेयान् स्वकर्म कृते मुक्तसङ्गस्ततो भूयान् अदुग्धा धर्ममात्मनः तस्मान्मय्यर्पिता शेष क्रियार्थात्मा निरन्तरः मय्यर्पितात्मनः पुंसो मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनसैतानि भूतानि प्रणमेद्बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवान् इति भक्तियोगश्च योगश्च मया मानव्युदीरितः ययोर्येकतरेणैव पुरुषः पुरुषं व्रजेते एतद्भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं दैवं कर्म विचेष्टितं रूपभेदास्पदं दिव्यं कालयित्यभिधीयते भूतानां महदादीनां यतो भिन्नदृशां भयं योऽन्तः प्रविश्य भूतानि भूतैरध्यखिलाश्रयः स विष्णुवाक्यो आदियज्ञोऽसौ कालः कलयतां प्रभुः न चास्य कश्चिद्धयितो न द्वेष्यो न च बान्धवः आविशत्यप्रमत्तोऽसौ प्रमत्तं जनमन्तकृते यद्भयाद्वाति वातोऽयं सूर्यस्तपति यद्भयात् यद्भयात् वर्षते देवो भगनो भाति यद्भयात् यद्वनस्पतयो भीता लताश्चौषधिभिः सह स्वे स्वे काले विगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीता नोत्सर्पत्युदधिर्यतः अग्निरिन्धे स गिरिभिः भूर्नमज्जति यद्भयात् नभो दधाति श्वसतां पदं यन्नियमाददः लोकं स्वदेहं तनुते महान् सप्तभिरावृतं गुणाभिमानिनो देवाः सर्गादिश्वस्य यद्भयात् वर्तन्ते अनुयुगं येषां वशये तच्चराचरम् सोऽनन्तो अन्तकरः कालः अनाधिरादिकृद्धव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकम्। ॐ इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलेयोपाख्याने 39. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।